Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 42 श्लोका 6 कुमारकस्य अस्य कुमारकस्यास्य कुमारकस्यास्य पयोधर अर्थिनः कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपद अम्बुज आहतं लोलपदाम्बुजाहतं प्ररोदने लोलपदाम्बुजाहतं कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतम् मया दृष्टम् अनः विपर्यगात् अनो विपर्यगात् मया दृष्टमनो विपर्यगात् इति ईश ते पालकबालका जगुः इतीश ते पालकबालका जगुः मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतम् मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतम् मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः
कुमारकस्यास्य पयोधरार्थिनः प्ररोदनीलोलपदाम्बुजाहतम् मया दृष्टमनो विपर्यगात् इतीश ते पालकबालका जगुः।